श्रीमद् वाल्मीकिरामायणं बालकाण्डं पञ्चपञ्चाशः सर्गः। वसिष्ठप्रेरितशबला निजावयवसृष्टबलेन विश्वामित्रसेनां निःशेषं बभञ्ज जिगांसया विश्वामित्रसुतशतं वसिष्ठो हुङ्कारेणैव भस्मतां निनाय आलोच्येतम् विश्वामित्रो अवशिष्टमेकं पुत्रं राज्ये नियोज्य तपस्तप्तुं हिमवन्तं ययौ। ततो मृढा प्राप्त सकल अस्त्रत्वेन दृप्तः सम्प्राप्य श्रम अस्त्रतेजसा मुनिजनान् समक्षोभय भयत् वसिष्ठोऽपि दण्डमुद्यम्याग्रे तस्थौ। ततस्तानाकुलान् दृष्ट्वा विश्वामित्रमोहितान् वसिष्ठश्चोदयामास कामधुक्सृजस्यो गतः। तस्याहुङ्कारे हुङ्कारतो जाता काम्बोजा रविसन्निभाः ऊदसंच्छातसम्भूता बर्बरा शस्त्रपाणयः। योने देशाच्च यवना शकृद्देशाच्च का स्मृताः रोमकूपेषु म्लेच्छाश्च हारिता सकिरातकाः। तैस्यन्निषूदितं सर्वं विश्वामित्रस्य तक्षणात् सपदादिकजं साश्वं सरतं रघुनन्दन। दृष्ट्वा निषूदितं सैन्यं वसिष्ठेन महात्मना विश्वामित्रसुतानां तु शतं नानाविधायुधम् अभ्यदावत् सुसंक्रुद्धं वसिष्ठं जपतां वरं हुङ्कारेणैव तान् सर्वान् निर्ददाह महान् ऋषिः। ते साश्वरतपादाता वसिष्ठेन महात्मना भस्मीकृता मुहूर्तेन विश्वामित्रसुतास्तथा। दृष्ट्वा विनाशितान् सर्वान् बलञ्च सुमहायशाः सव्रीढं चिन्तया विष्टो विश्वामित्रोऽभवत्तदा। समुद्र इव निर्वेगो भग्नं दष्ट्र इवोरगः उपरक्त इवाधित्यः सद्यो निष्प्रभतां गतः। हतपुत्रबलो दीनो लूनपक्ष इव द्विजः हत सर्वबलोत्साहो निर्वेदं समपद्यत। सपुत्रमेकं राजाय पालयेति नियुज्य च पृथिवीं क्षत्रधर्मेण वनमेवाभ्यपद्यत। स गत्वा हिमवत्पार्श्वे किन्नरोग सेवितम् महादेवप्रसादार्थं तपस्तेपे महातपाः। केनचित्त्वत कालेन देवेशो वृषभध्वजः दर्शयामास वरदो विश्वामित्रं महामुनिं। किमर्थं तप्स्यसे राजन् ब्रूहि यत्ते विवक्षितं वरदोऽस्मि वरो यस्ते काङ्क्षितस्सोऽभिधीयताम्। एवमुक्तस्तु देवेन विश्वामित्रो महातपाः। प्रणिपत्य महादेवं विश्वामित्रो ब्रवीतिदं यदि तुष्टो महादेव धनुर्वेदो ममानघ। साङ्गोपाङ्गोपनिषदः सरहस्य प्रदीयताम्। यानि देवेषु शास्त्राणि दानवेषु महर्षिषु गन्धर्वयक्षरक्षसु प्रतिभान्तु ममानघ। तव प्रसादाद्भवतु देवदेव
ममेप्सितम् एवमस्त्वविति देवेशो वाक्यमुक्त्वा गतस्तत प्राप्य शास्त्राणि देवेशाद् विश्वामित्रो महाबलः दर्पेण महता युक्तो दर्पपूर्णो अभवत् तदा विवर्धमानो वीर्येण समुद्र इव पर्वणि इतं मेने तदा राम हतं मेने तदा राम वसिष्ठम् ऋषि सत्तमम् हतं मेने तदा राम वसिष्ठम् ऋषि सत्तमम् ततो गत्वाश्रमपदं मुमोचास्त्राणि पार्थिवः यैस्तत्तपोवनं नाम निर्दग्धं शास्त्रतेजसा उदीर्यमानमस्त्रं तत्विश्वमित्रस्य विश्वामित्रस्य धीमतः दृष्ट्वा विप्रधृता भीता मुनयः शतशोदिशः वसिष्ठस्य च ये शिष्या ये च वै मृगपक्षिणः विद्रवन्ति भयात् भीता नानादिग्भ्यः सहस्रशः वसिष्ठस्याश्रमपदं शून्यमासीन्महात्मनः मुहूर्तमिव निःशब्दम् आसीद् ईरिण सन्निभं वदतो वै वसिष्ठस्य मा भैरिति मुहुर्मुहुः नाशयाम्यद्य गाधेयं निहारमिव भास्करः एवमुक्त्वा महातेजा वसिष्ठो जपताम्बरः विश्वामित्रं तदा वाक्यं सरोषमिदमब्रवीत् आश्रमं चिरसंवृद्धं यद्विनाशितवानसि दुराचारो हि यन्मूढस् तस्मात् त्वं न भविष्यसि इत्युक्त्वा परमुक्रुद्धो दण्डमुद्यम्य सत्वरः विधूम इव कालाग्निर् यमदण्डमिवापरम् इत्याशे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे पञ्चपञ्चाशः सर्गः